दशकं 41 भूदना देहदाहः कृष्णलालन आह्लाद च व्रजेश्वरः शौरिवसो निशम्य समाव्रजन्नन्द्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित् पदार्थं चरणं गतस्त्वां निशम्य गोपीवचनादुदन्तं सर्वे अपि गोपा भयविस्मयान्ताः त्वत्पादितं घोरपिशाचदेहं देहुर्विदूरे अथ कुटारकृतं त्वत्पीतभूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः संगामदाता तथा संगामदाता करवः किमेषा किं शान्तनो कौ कुलवो अथ वेदी मदङ्गसङ्गस्य बलन्न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लभतल्लजेभ्यस्त्वं भूतनामादनुता सुगन्धिं चित्रं पिशाच्या न हतः कुमार चित्रं पुरैवागतिशौरिणेतम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेन्यमाङ्क्षीत् दिने दिने अथ प्रतिवृद्धलक्ष्मी रक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादैवासुदेव प्रमोदसान्द्रः परितो विरेजे गृहेषु ते कोमलरूपहासम् इतगता सङ्गुलितागमन्यः वृद्धेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमद्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन ये ह्येहि मामित्युपसार्य पाणिं त्वयि शकिं किं न कृतं वधूभिः भवद्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालम्बिलोलम्बतुलामलासीः निपाययन्ती स्तनमङ्गकं त्वां विलोकयन्ती वदनं हसन्ती दशां यशोदा कथमान्न बेजे सदा श्रुतः पाहि हरे गतान्माम्। दशकं 42 सकटासुर निग्रहः गतावपि जन्मर्क्षतिने तव प्रभो निमन्त्रितज्ञातिवधूमहीसुरा महानसस्त्वां सविते निधाय सा महानसादौ ववृते व्रजेश्वरी ततो भवत्राणनियुक्तपालक प्रभीतिसङ्ग्रन्दन सङ्कुलारवैः विमिश्रमस्राविभवत्समीपतः परिस्फुटत्तारुचटच्चटारवः ततस्तथा कर्णनसम्प्रमस्रम प्रकम्पि वक्षोजपराव्रजाङ्गनाः भवन्तमन्तर्ततृषु सममन्ततो विनिष्पदद्दारुणदारुमध्यकं शिशोरहेर किं किमभूदिति धृतं प्रदाव्यनन्दः पशुपाच्च भूसुराः भवन्तमालोक्य यशोदया धृतं समास्व सन्नश्रुजलार्द्रलोचनाः कस्कोनुगौतस्कुतयेष विस्मयो विसङ्कटं यच्चकटं विबाडितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिका तत्तकरास्त्वदीक्षकाः कुमारकस्यास्य भयोदरार्दिनः प्ररोदने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यका दितीशते बालकपालका जगुः पियादता किञ्चित् जानतामितं कुमारगाणामतिदुर्घटं वसः भवत्प्रभावा विदुरैरितीरितं मनाकिवाशङ्क्यत दृष्टभूतनैः प्रवाळताम्रं किमितं पदं शतं
सरोजरम्यौ नुकरौ विरोजितौ इति प्रसर्बत्करुणातरङ्गितास्त्वदङ्गमापसृ प्रसुरङ्गना जनाः अये सुतं देहि जगत्पते कृपा तरङ्गपादात् परिपादमध्यमे इति स्म सत्कृत्य पिता त्वतङ्गगं मुहुर्मुहुः सलिष्यति जातकण्टकः अनोलिनीलः किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजो अपि नो दृष्टममुष्य तद्गतं सशुत्सत्वे द्वैलीनवान् ध्रुवं प्रबोधितैस्तस्त्र ततो द्विजादिभिर्विशेषतो लम्बितमङ्गलाशिषः व्रजन्निजैर्बाल्यरसैर्विमोहयन् मरुत्पुराधीशरुजां जहीहि मे। दशकं 43 तृणावर्तवदः कामे गता गुरुमरुत्पुरनादवोडुं गाढाधिरूढगरिमाणमपारयन्ति माता निधाय शयने किमितं पदेति ध्यायन्त्यचेष्टदगृहेषु निविष्टसङ्गा तावद्विदूरमुपकर्णितघोरघोष व्याजृम्बिभां सुपटली परिभूरितासः वाद्यावपुसकिल दैत्यवरस्त्रिणावर्ताख्यो जहार जनमानसहारिणं त्वाम् उद्दामपां सुतिमिरागददृष्टिपाते द्रष्टुं किमप्यकुचले पशुपाललोके हा बालकस्य किमिति तदुपान्तमाप्ता माता भवन्तमवविलोक्य भृशं रुरोद तावत् सदा नववरो अपि च दीनमूर्तिर्भावत्कपारपरितारणलूनवेगः सङ्कोचमाप तदनुशतपां सुघोषे घोषे व्यतायत भवज्जननी नितातः रोदोपकर्णनवसवसातुपगम्य गेहं ग्रन्थः सुनन्दमुखगोपकुलेषु दीनः त्वां दानवस्व किल मुक्तिकरं मुमुक्षुस्त्वय्यप्रमुञ्चति पपातवियत्प्रदेशात् रोदाकुलास्तदनुगोपगणा बहिष्ट पाषाणभृष्टभुवि देहमदित्तविष्टं प्रैक्षन्तहन्त निबदन्त मुमुक्ष्यवक्ष सक्षीणमेव च भवन्तमलं हसन्तं करावप्रभातपरिविष्टगरिष्ठदेह मृष्टा सुदुष्टतनुजोपरि दृष्टहासम् आज्ञानमम्बुजकरेण भवन्तमेद्य गोपाददुर्गिरिवरादिव नीलरत्नम् एकैकमासु परिगृह्य निगामनन्दन् नन्दादिगोपपरिरब्धविसुम्बिताङ्गम् आतातु कामपरिशङ्कितगोपनारी हस्ताम्बुजप्रपतितं प्रणुमो भवन्तम् भूयो अभिकिन्नो कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयता सुतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्तवदनाय वदवनाय विभो त्वमेव वादात्मकं दनुजमेव मयि प्रदुन्वन् वादोद्भवान् मम मदान् किमुनोदुनोषि किं वा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनं मुहूर्तये त्वाम्। दशकं 44 नामकरणं जातकफलकथनं च गूढं वसुदेवकिराकर्तुं दे निष्क्रियस्य संस्कारान्
हृत्कतहोरातत्तो गर्ग मुनिस्त्वद्गृहं विभो गतवान् नन्दो अथ नन्दितात्मा बृन्दिष्टं मानयन्नमुं यमिनां मन्दस्मिताद्रमुचे त्वत् संस्कारान् विधातुमुत्सुगतिः यदुवंशाचार्यत्वात् सुनिवृत मिदमार्यकार्यमिति कथयन् गर्गो निर्गतपुलकचक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्दनाम्नो वा इति नूनं गर्गमुनिचक्रे तव नाम रहसि विभो कृषितादुनकाराभ्यां सत्तानन्दात्मदां किलाभिलभत् जगदकगर्षित्वं वा कथयत् ऋषिकृष्णनाम ते व्यतनोत् अन्यांश्च नाम भेदान् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावं न्यकथत् त्वामप्रकाशयन् पित्रे स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनश्चोकैः दृह्यति यः स तु नश्येदित्यवदत्ते महत्त्वं ऋषिवर्यः जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदं श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिं ऋषिरुषे अमुनैव सर्वदुर्गं दरिदास्त कृतास्तमत्र दिष्टत्वं हरिरेवेद्यनपि लभन्नित्यादि त्वामवर्णयत् स मुनिः गर्गे अथ निर्गते अस्मिन् नन्दित नन्दादिनन्द्यमानस्त्वं मद्गतमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश दशकं 45 बाललीला ऐसबलमुरारे पाणिजानुप्रचारैः किमपि पवनभागान् भूषयन्तौ भवन्तौ चलितचरणगञ्जौ मञ्जुमञ्जीरसिञ्जा श्रवणकुतुकबाजौ सेरदुच्चारुवेगात् मृदुमृदुविकसन् दावुन्मिषत्तन्दवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्तव्याकलकङ्कणाङ्गौ मतिमहरतमुच्चैः पश्यतां विस्वन्रोणाम् अनुसरति जनौके कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याघसन्धौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टि किमिव न विदधाते कौतुकं वासुदेव धृतगतिषु वदन्ता उद्दितौ लिप्तभङ्गौ दिवि मुनिविरभङ्गैः सस्मितं वन्द्यमानौ धृतमदजननीप्यां सानुकम्पं गृहीतौ मुहुरपि परिरप्तौ द्राक्युवां सुम्पितौ च स्नुतकुचपरमङ्गे तारयन्ती भवन्तं तरलमति यशोदास्तन्यतादन्यदन्या कपटपशुपमध्ये मुक्तहासाङ्कुरं ते दसनमुकुटहृद्यं वीक्ष्य वक्त्रं जहर्ष तदनुचरणचारी तारकैः सागमारान् निलयत दिशु देलन् बालसाफल्यशाली पवनसुखविलालान् वत्सकामच्चानुधावन् कथमपि घृत हासैर्गोपकैर्वारितो अभूः हलधरसहितस्त्वं यत्र यत्रोभयातो विवशपतितनेत्रास्तत्र तत्रैव गोप्यः विकलितगृहकृत्या विस्मृतापत्यभृत्याः मुरहरमुहुरद्यन्ताकुला नित्यमासन् प्रतिनवनवनवनीतं गोपिका दत्तमिच्छन्
कलपतमुपगायन् कोमलं कापि नृत्यन् सदय युवतिलोकैरर्पितं सर्प्रसन्नन् क्वचन नवविपक्वं दुग्धमप्याभिवस्त्वं मम खलु बलिगेहयाचनं जातमास्ताम् इह पुनरपलानामक्रतो नैव कुर्वे इति विहितमतिः किं देवसन्ध्यज्जयाञ्चां तदिकृतमहरस्त्वं चारुणाचोरणेन तव दधिकृतमोषे घोष योषा जनाना मभजत हृतिरोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यतास्त्वं स मम समयरोगान् वातगेहातिनाथः शाकाग्रेतवितुं विलोक्य फलमित्यं पाञ्चदातुं मुहुः सम्प्रात्यात तथा तदीयवचसा प्रोक्षिप्तबाहौद्वयी चित्रं देवच्चीसते करमगात् किं ब्रूमहे सम्पतः ज्योतिर्मण्डलपूरिता किल वपुः प्राकाविराट् रूपताम् किं किं पतेतमिति सम्भ्रमभाजमेनं ब्रह्मार्णवेक्षणममुं परिमज्जतातं मायां पुनस्तनयमोहमयीं विदन्वन् आनन्दचिन्मय जगन्मय पायि रोगात् दशकं 46 कृष्णस्य वदने यशोदया लोकानां दर्शनम् अयि देवपुरा किल द्वयि स्वयमुद्दानसये सनन्दये परिजृम्भणतो व्यपावृते वदने विश्वमचष्टवल्लवी पुनरभ्यदपालकैः समं द्वयि लीलानिरते जगत्पते बलसञ्चयवञ्चनकृता तव मृत् भोजनमु सुरर्भगाः ऐते प्रलयावतौ विभो क्षितितो याति समस्तभक्षिण मृदुपासनतो रुजा भवेतिति भीता जननी सुकोपसा अयि दुर्विनयात्मकद्वया किमु मृत्सा पदवत्सपक्षिता इति मातृगिरं शिरं विभो विदतां त्वं प्रतिजगिषेहसन् ऐते सकलैर्विनिश्चिते विमतिश्चेत्त्वदनं विदार्यताम् इति मातृविभर्सितो मुखं विकसत्पद्मनिभं व्यधारयः अभिमृल्लवदर्शनोत्सुकां जननीं तां बहुदर्पयन्निव पृथिवीं निखिलां न केवलं भुवन्नान्यप्यखिलान्यदीदृशाः गुहचित्त्वनमम्बुधिः क्वचिदप्रं गुहचित्रसादलं मनुजादनुजाः क्वचित्सुराः ददृशे किन्न तथा तदानने कलशाम्बुदिशायिनं पुनः परवैकुण्ठपदादिवासिनं स्वपुरश्च निजार्भगात्मकं गदिता त्वां न तदर्श सामुखे विकस्भुवने मुखोदरे ननु भूयो अभितता विदाननः अनया स्फुटमीक्षितो भवानन हस्तां जगतां पदातनोत् धृततत्त्वधियं तथाक्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदि सेत्युपासजन् भगवन्तद्भुतपाल पाहि माम्। दशकं 47 उलूकलबन्धनम् एकताततिविमादकारिणीं मातरं समुपसेदिवान् भवान् सदन्यलोलुपदया निवारयन् नङ्गमेद्यपपिवान् पयोदरौ अत्तपीतकुचपुट्मळे द्वयी स्निग्धहासमधुराननाम्बुजे दुग्धमीशदहने परिसृतं दत्तुमासु जननी जगामते सामिपीतर, सबङ्गसङ्कत, सभङ्गसङ्कत, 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 सभङ्गसङ्कत,
क्रोधभारपरिभूतचेतसा मन्ददण्डमुपगृह्य पाठितं हन्तदेव दतिभाजनं त्वया उच्चलध्वनितमुच्चकैस्तथा सन्निशम्य जननी समादृता द्वत्यैषो विसरवत्तदर्शसा सत्य एव दतिविस्तृतं क्षितौ वेदमार्गपरिमार्गितं वृषा त्वामवीक्ष्य परिमार्गयन्त्यसौ सन्तदर्श सुकृतिं युलूकले दीयमाननवनीतमोदवे त्वां प्रगृह्य पदद्वीतिभावना बासुरानन सरोजमासु च रोषरूषितमुखी सखी पुरो वन्दनाय रचनामुपादते बन्धुमिच्छति यमेव सज्जन तं भवन्तमयि बन्धुमिच्छति सा नियुज्य रचनागुणान् बहून् दिव्यगिङ्गलो नमखिलं कीलक्षत विस्मितोस्मितसखी जनेक्षितां स्विन्नसन्नवपुषं निरीक्ष्यतां नित्यमुक्तवपुरभ्यहो हरे बन्धमेव कृपया अन्वमन्यताः स्तीयतां चिरमुलूकले कलेत् यागता पवनमेव सायता प्राकुलूकलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः यत्यपाशसुखमो विभो भवान् संयतः किमो सपाशया अनया एवमादिदिविजैरविष्टुतो वादनात् परिपाहि मां गतात्। दशकं 48 नळकूबर मणिग्रीवयोः शापमोक्षः। मुदासुरौ कैस्तव मुदारसम्मतैः उदीय दामोदर इत्यभिष्टुतः मृदुतरः स्वैरमुलूकले लगन् न दूरतो द्वौ कगुबावुतैक्षताः कुबेरसूनुर्नळकूपरापितः परो मणिग्रीव इति प्रदागतः महेशसेवादिगतस्त्रियोत्मतौ चिरं किल त्वद्विमुखावकेलतां सुराभगायां किल तौ मतोद्घटौ सुराभगायत् बहुयौवताद्वृतौ विवाससौ केळिपरौ स नारदो भवत्पदैकप्रवणो निरीक्षत पिया प्रियालोकमुपात्तवाससं पुरो निरीक्ष्यामि मदान्तचेतसौ इमौ भवद्भक्त्युपशान्तसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखं युवामवाप्तौ ककुपात्मतां चिरं हरिं निरीक्ष्यातपदं स्वमाप्नुतम् इति ऋतौ तौ भवति क्षणस्पृगां गतौ व्रजान्ते ककुपौ बभूवतुः अतन्त्रमिन्द्रद्रुयुगं तदावितं समेयुषामन्तरकामिना द्वया चिरायितोलूकलरोदनिर्दुतौ चिराय जीर्णौ परिपातितौ धरो अपाजिसागित्वितयं यथाद्वया तदैव तद्गर्भतलान्निरेयुषा महात्विषायक्षयुगेन तक्षणा तबाजिगोविन्द भवनाभिस्तवैः इहान्यभक्तो अभिसमेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादाद् भवदङ्घ्रिमागतौ गतौ वृणानौ खलु भक्तिमुक्तमां ततस्तरुद्धारणदारुणारव प्रकम्पि संवादिनि गोपमण्डले विलज्जितत्वज्जनैर्निमुखेक्षिणा
व्यमोक्षिनन्देन भवान् विमोक्षतः महीरुहोर्मध्यगतोपदार्पगो हरेः प्रभावात् परीक्षतो अधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गतात्. दशकं 49 बृन्दावन प्रवेशः. भवत्प्रभावा विधुरा हि गोपास्तरुप्रभातादिगमत्र गोष्ठे अहेतुमुत्पादगणं विसङ्ख्य प्रयातुमन्यत्र मनोविनेविदेनुः तत्रोपनन्दापितगोपवर्यो जगौ भवत्प्रेरणैरनूनम् इतः प्रदिश्यां विपिनं मनोज्ञं बृन्दावनं नाम विराजतीति. बृहत्वनं तत्खलु नन्दमुख्या विदाय कौष्ठीनमतक्षणेन त्वदन्वितध्वजननी निविष्टगरिष्ठया नानुगता विसेलुः अनो मनोज्ञत्वनितेऽनुपाळि पुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायतमार्गदैत्यं निरीक्ष्य बृन्दावनमीशनन्दत् प्रसूनकुन्दप्रमुखद्रुमौकम् अमोददाच्चात्वल सान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टसोपम् नवाकनिर्म्यूढनिवासमेधेष्वशेषगोपेषु सुखासिदेषु वनश्रियं गोपकिशोरपाणि विमिश्रितः पर्यकलोकतास्त्वम् अरालमार्गागतनिर्मलाभां मरालकूजाकृतनर्मलाभां निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वं मयूरकेकाशदलोपनीयं मयूकमालासफलं मणीनां विरिञ्चलोकस्पृशमुच्चन् शृङ्गैर्गिरिं च गोवर्धनमैक्षतास्त्वं समं ततो गोपकुमारकैस्त्वं समं ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्तजां राघवतीमिवैकां तथा विदे अस्मिन् विपिने वशव्ये समुत्सुको वत्सगणप्रचारे चरान् सरामो अथ कुमारगैस्त्वं समीरगेहाधिप पाहि रोगात्. दशकं 50 वत्स असुरभग असुरयोः वधः. तरलमधुकृद्वृन्दे बृन्दावने अथ मनोहरे पशुपसि शिशुभिः साकं वत्सानुपालनलोलुभः हलधरसखो देव श्रीमन् विचेरितधारयन् कवलमुरळीवेत्रं नेत्राभिरामधनुद्युतिः विहित जगति रक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत्सम्पूरितं तरुवल्लरी सलिलताणी गोत्र क्षेत्रादिकं कमलापते विलसतुलभे कान्तारान्ते समीरणशीतले विपुलयमुनादिरे गोवर्धनाचलमूर्धसु ललितमुरळीनाद सञ्चारयन् खलु वासकं क्वचन दिवसे दैत्यं वत्साकृतिं तमुदैक्षताः प्रभसविलसत्पुच्छं विच्चायतो अस्य विलोकयन् किमपि वलितस्कन्दं रन्ध्रप्रदीक्षमुदीक्षितं
तमतचरणे बिभ्रामयन् मुहुरुच्चकैः गुहचनमहावृक्षे शिक्षेपित शतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतजन जवक्षुण्ण शोणीरुहक्षतकानने दिवि परिमिलद्वृद्धाः बृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदागरे सुरभिलतमामूर्धन्योर्ध्वं कुतः कुसुमावली निपतति तदेत्युक्तो बालैः सहेन मुदैरयः जडिति जनुजक्षेपेणार्ध्वं जडिति दनुजक्षेपेणोर्ध्वं कतस्तरुमण्डलात् कुसुमनीकरसो अयं नूनं समेति च नैरिति क्वचन दिवसे भूयो भूयस्तरे परुषादपे तपनतनाया पातः पादुं गता भवतातयः चलितकरुतं प्रेक्षामासोर्पकं खलु विस्मृतं क्षितितरगरुच्चेते कैलासशैलमिवापरं पिबति सलिलं गोपव्राते भवन्तमभिधृत सकिल निखिलन्न निप्रख्यं पुनर्धृतमुत वमन् तलयितुमगात्रोड्याः कोट्यतथा असुभवान् विभो हलजनपिता सुञ्चु चञ्चु प्रगृह्य ददारतं सपति सहजां सन्द्रष्टुं वा मृतां खलु भूतनाम् अनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा समननिलयं याते तस्मिन् भगे सुमनो गणे किरति सुमनो बृन्दं बृन्दावनाद्गृहमय्यताः ललितमुरळीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगं या राधारूढ मोदमोदीक्षितः जनितजननी नन्दानन्द समीरणमन्दिर प्रतितवसते शौरे दूरीकुरुष्व ममामयान्।